श्रीमङ्गलमूर्तये नमः। अथ श्री सूर्यकवच स्तोत्रम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्रम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी। श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्रम्।
ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां
पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां
पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां
पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां
पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां
पीडां हरतु मे सिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे सिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो
लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी
श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः
विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतद् उदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। अथ श्री नवग्रह पीडाहर स्तोत्र। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुधासनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे तमः अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे शिखी श्रीनवग्रह देवार्पणमस्तु।